हरिः ॐ देवीं वाजमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेशमूर्जन्दुहानादेनुर्वागस्मानुपसुष्टतैतो अयं मुहूर्तः सुमुहूर्तो अस्तु यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोत्वं स्मरणात्वं सां सर्वतो जयमङ्गलम् शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रीकं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूते ध्रुवानीतेर्मतिर्ममः स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं प्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके हिरण्ये त्र्यम्बके देवी नारायण नमोस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः शचीपुरन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः सीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो नमः आजम्य प्राणानायम्याम् ओं केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविंदाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अदोक्षयाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः ओं अरहे नमः श्रीकृष्णाय नमः प्राणानायम्य उत्तिष्ठन्तु भूतपिशाचा एते भूमिभारका एतेषां विरोधेन ब्रह्मकर्म समारवे ओं भुः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओं आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरम् ओं ममोपात्तदुर्तक्षेद्वारः श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणादित्यपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णार्गोदावर्योर्मध्यदेशे शोभनगृहे समस्तदेवता ब्राह्मणसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन संवत्सरे आयने ऋतौ मासे पक्षे तिथौ वासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गुणविशेषणविशिष्टायां शुभतिथौ श्रीमान् गोत्रः नामधेयः श्रीमतगोत्रस्य नामधेयस्य ममोपात्तदुर्तक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थम् आयुष्याभिवृद्ध्यर्थं पाणिग्रहणाख्यं कर्म करिष्यमाणसतङ्गत्वेन तदादौ शुभ्यर्थं वृद्ध्यर्थं शान्त्यर्थम् अभ्युदयार्थं च महाजनैः सह स्वस्ति पुण्यावाचनं करिष्ये अत निर्वग्नेन परिसमाप्त्यर्थं श्रीमहागणाधिपतिपूजां च करिष्ये कलशं गन्धपुष्पाक्षतैरभ्यर्चा ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले तत्रस्थितोद्ब्रह्मा मध्ये मारुक्नासदः कुक्षोदो सागरात् सर्वे सप्तद्वीपो सुन्दर ऋग्वेदोद यजुर्वेदः सामवेदोदर्वणः अङ्गैश्च शैताः सर्वे कलशामुसमाश्रितः आकलशेषु धावति पवित्रे परिशिच्ये उत्तैर्वत्यग्नेषु वर्धते आपो वायुगुं सर्वं विश्वभूतान्यापः प्राणव आपः पशव आपो अन्नमापो अमृतमापो विराडापस्वराडापश्चन्दागुश्चापो ज्योतिगुश्चापो यजुगुश्चापो सर्वदेवता आपवो गंगे च वने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी संदंक्रो आयान्तु श्रीमहागणाधिपतिपूजार्थं मम दुर्दक्षेकारकः कलशोदकेन पूजा द्रव्याणि च सम्प्रोक्ष देवमात्मानं च सम्प्रोक्ष ओं असुनीते पुनरस्मात् चक्षुः पुनः प्राणं हिनो देहि भोगं जोक्पस्येम सूर्यमुच्चरन्तमनुमते मुडयान स्वस्तिः अमृतं वै प्राणामृतमापः प्राणानैव यदास्तानुपाहुयते स्थिरो भव
वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु। ओम गणानां त्वा गणपतिं अवामहे कविं कवीनामुपस्त्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनुशृण्वन्नोतिभिस्ये साधनं श्रीमहागणाधिपतये नमः। ध्यानं समर्पयामि आवाहनं समर्पयामि सुवर्णरत्नखचितसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोरर्घ्यं समर्पयामि शुद्धाचमनीयं समर्पयामि आपो इष्टामयो भवः स्थानमूर्तिदातना महेणाय चक्षुषे यवस्योतमोरसः तस्य भाजयते अनः उशतीरिवः मातरः तस्मा रङ्गामामवः यस्य क्षयाय जन्यता पोजनयता जनः। श्रीमहागणाधिपतये नमः। शुद्धोदकस्नानं समर्पयामि स्नानान्तरं शुद्धाचमनीयं समर्पयामि। ओम अभिवस्त्रः शोषणः निर्षाविधेनो सुदूयः पूयमानः अभिचन्द्रार्भर्तवेनो हिरण्यवृश्वा रजनो देव सोमः। महागणाधिपतये नमः। वस्त्रयुग्मं समर्पयामि वस्त्रदानानन्तरं शुद्धाचमनीयं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापति अजसः च पुरस्तात् आयुष्यमुग्रं प्रतिबन्ध शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। श्रीमहागणाधिपतये नमः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतधारणानन्तरं शुद्धाचमनीयं समर्पयामि। गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीषिणे ईश्वरेगं सर्वभूतानां त्वामिहोपावये श्रियं श्रीगन्धं समर्पयामि। श्रीगन्धं चन्दनोर्मिश्रितं कर्पूरेण सुसंयुतं विलेपनं सर्वश्रेष्ठतीर्थं पृष्यतां। महागणाधिपतये नमः। श्रीगन्धं समर्पयामि। आयने ते परायणे दूर्वारोहन्तु पुष्पिणे सदा अश्च पुण्डरीकानि समुद्रस्य गृहे। श्रीमहागणाधिपतये नमः। गन्धस्योपरि अलङ्करणार्थम् अक्षतां समर्पयामि पुष्पैः पूजयामि। ओम सुमुखाय नमः। ओम एकदन्ताय नमः। ओम कपिलाय नमः। ओम गजकर्णिकाय नमः। ओम लंबोदराय नमः। ओम विकटाय नमः। ओम विघ्नराजाय नमः। ओम गणाधिपाय नमः। ओम धूमकेतवे नमः। ओम गणाध्यक्षाय नमः। ओम बालचंद्राय नमः। ओम गजाननाय नमः। ओम वक्रतुंडाय नमः। ओम शूर्पकर्णाय नमः। ओम हेरंबाय नमः। ओम स्कंदपूर्वजाय नमः। ओम श्रीमहागणाधिपतये नमः। षोडशोपचार पूजां समर्पयामि। वनस्पत्यु तस्य दिव्ये नानागन्धेषु संयुतम् आग्रहे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। श्रीमहागणाधिपतये नमः। धूपमाघ्रापयामि। साध्यं तिवर्तसंयुक्तं वह्निनायोजितं प्रियं गृहाण मङ्गलं दीपं त्रैलोक्यं तिमिराभः भक्त्या दीपं प्रयच्छामि। देवाय परमात्मने त्रायमार्कात् घोरादिवदो नमस्तुते। दीपमाघ्रापयामि। दीपं दर्शयामि। श्रीमहागणाधिपतये नमः। दीपं दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। नैवेद्यम् ओं भूर्भुवस्वः ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यन्तवर्तेन परिषिञ्चामि। अमृतमस्तमृतोपसनवसी स्वाहा। नैवेद्यं षट्रसोपेतं परलड्ढूकसंयुक्तं भक्षभोज्यमः समायुक्तं नैवेद्यं प्रतिगृह्यतां। महागणाधिपतये नमः। महानैवेद्यं समर्पयामि। ओं प्राणाय स्वाहा अपानाय स्वाहा ओं व्यानाय स्वाहा ओं उदानाय स्वाहा ओं समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृतापितानमसि उत्तरापोषणं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। शुद्धाचमनीयं समर्पयामि। पूगीफलैः सकलकर्पूरैर्नागवल्लिधृतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां। महागणाधिपतये नमः। ताम्बूलं समर्पयामि। कृतवर्तिसहस्रैश्च कर्पूरैः शकलैस्तदा नीराजनं मया दत्तं गृहाण वरदो भवः। श्रीमहागणाधिपतये नमः। नीराजनं समर्पयामि। सुमुखश्च कदन्तश्च कपिलो गजकर्णिकः लंबोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वज षोडशैतानि नामानि यप्पटे शृणुयादिभिः विद्यारम्भे विवाहे च प्रवेशे गृहे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य जायते। श्रीमहागणाधिपतये नमः। सुवर्णमन्त्रपुष्पं समर्पयामि। यानि कानि च पापानि जन्मान्तकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माणां पापात्मा पापसम्भवः ताइमां कृपया देवा शरणागतवत्सला अन्यदा शरणनास्ति त्वमेव शरणं मम तस्मात् कारुण्यभवेन रक्ष रक्षगणाधिपः। श्रीमहागणाधिपतये नमः। नमस्कारान् समर्पयामि। विघ्नेश्वराय वरदाय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्तप्रसन्नवरदाय नमो नमस्ते। यस्य मुख्याः नामोक्त्यादव पूजा क्रियादिषु नूनं सम्पूर्णं साम्याति सद्यो वन्दे समच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं जगत्पते यत्पूजितमया देवा परिपूर्णतस्मै अनयाद्यावाहनादि षोडशोपचार पूजया भगवान् सर्वात्मका महागणाधिपति सुप्रीतो वरदो भूत्वा उत्तरे शुभकर्मण्य विघ्नमस्तु भवन्तो ब्रुवन्तो उत्तरे शुभकर्मण्य विघ्नमस्तु। श्रीमहागणाधिपति प्रति
श्रीमहागणाधिपतिप्रसादं शिरसा गृह्णामि यज्ञेन यज्ञमनदेवातान् धर्माणि प्रथमान्यासन्ते हनाकमहिमानसन्ते यत्र पूर्वे साध्याः सन्ति देवा महागणाधिपतिं यथास्थानम् उद्वासयामि वक्रतुण्डाय विद्महे पवमानाय धीमहि तन्नो दन्ति प्रचोदयात् वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा शोभनार्थं पुनरागमनाय च ओं तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् आवाहनं न जानामि विसर्जनं पूजां च न जानामि क्षम्यतां जगन्नाधिपः ॐ तत्सत् इति गणपतिपूजा